सुराना आपका इस पारायण श्रृंखला में सहर्ष स्वागत करता हूँ। जो वैद्य विद्यार्थी पहली बार जुड़े हैं उनके लिए बतला दूँ कि पारायण ये भगवान चरक से, भगवान सुश्रुत से, वाग्भट से, उन महर्षियों से जुड़ने का एक बहुत ही आसान तरीका है। हम पारायण के माध्यम से रोज 4-4 अध्याय सिर्फ श्लोकों का उच्चारण करते हैं, जिससे तन्मयता से करते हैं, भक्ति भाव से करते हैं, बिना खुद की बुद्धि लगाए करते हैं। इसी वजह से या इसी के कारण हम उन सात्विक फ्रीक्वेंसीज से, उन वाइब्रेशंस से खुद को मैच कर पाएंगे या कर सकते हैं जिन फ्रीक्वेंसीज की बदौलत उन्होंने ये श्लोकों की रचना की थी। ये सब करने से हमारी प्रज्ञा की विशुद्धि भी होती है और प्रज्ञा विशुद्धि होने से विजडम प्रकट होने लगता है। सिर्फ नॉलेज होना, इन्फॉर्मेशन होना ये आसान सी बात है, लेकिन विदाउट विजडम दैट नॉलेज कैन नॉट बी इम्पार्टेड इन योर लाइफ्स एंड ऑल्सो इन द लाइफ्स ऑफ अदर्स. So to increase our wisdom, to increase the emotional quotient of ourselves, to increase our spiritual quotient, to make a better version of ourselves as a human being and as Vaidyas, Parayan is a great way of getting connected to such kind of things. इसमें आपको तन्मयता से, भक्ति भाव से करना है, सिर्फ उच्चारण करना है श्लोकों का, ज़्यादा सोचना नहीं है, उसके अर्थों का अर्थ लगाने की कोशिश नहीं करना है। हम हमेशा चरक स्वार्थ के लिए पढ़ते आए हैं, जब भी जो श्लोक चाहा उसे पढ़ लिया, लेकिन कभी भी चरक को चरक के लिए नहीं पढ़ा है। तो पारायण चरक को चरक के लिए पढ़ना है, उसने जैसे लिखा है सिर्फ उसे पढ़ना है। अपने आप उसके पीछे का जो मतितार्थ है, जो बिटवीन द लाइन्स मीनिंग है, जो बिटवीन द वर्ड्स मीनिंग है, जो साइलेंस है, वो चरक का हमें समझ में आने लग जाएगा। और वो समझने मात्र से आप में ऐसे चेंजेस होने लग जाएंगे कि जिससे आप आयुर्वेद के और करीब आ जाओगे, आप अपने रुग्णों के और करीब आ जाओगे और एक अमूलाग्र बदल आपकी ज़िंदगी में आ जाएगा। पारायण करते वक्त ये ध्यान रखिएगा कि आपकी तर्जनी उंगली उन शब्दों पर से घूमेगी। चरक संहिता में जो श्लोक आप पठन कर रहे हो, बोलते बोलते उस उंगली को वहाँ से घुमाना है। स्पर्शनेंद्रिय के माध्यम से, ये वायु की जो उंगली है उसके माध्यम से, ये प्राण की शक्ति हम सभी में इससे संचालित होती है, जिससे वो शब्द हमारे हर एक सेल्यूलर लेवल पर काम करते हैं, जिसे कि हम सेल्यूलर इंटेलिजेंस कहते हैं। बहुत सारा हमारा सेल्यूलर इंटेलिजेंस है जो अनकॉन्शियस है, जो चल रहा है लेकिन हमें पता नहीं है। तो ये करने से हमारा अनकॉन्शियस इंटेलिजेंस जो है वो हमें समझने आने लग जाता है और हम सटल चेंजेस जो हमारे बॉडी में होते हैं उसके अनुरूप डिसीजन मेकिंग पावर हमारी होने लगती है, और जिसकी वजह से लॉ ऑफ अट्रैक्शन हमारी लाइफ में काम करने लगता है। तो आइए शुरू करते हैं कल्पना चतुष्क 13 अध्याय से। तत्पूर्व आतुर रक्षा सूत्र अत्यंत भक्ति भाव से सभी जीवों के सुखी होने के लिए अनुकंपा भरे स्वर से हम इसका उच्चारण करेंगे। अपने हृदय पर हाथ रखिएगा और विजुअलाइज कीजिएगा हर एक प्राणी को, चींटी से लेकर हाथी तक, जिसकी जो वेदना है वो हमारे सद्भावना से, हमारे अंतःकरण की पावनता से दूर हो जाए। इसी भावना से आइए चरक सुश्रुत सूत्र स्थान 5 अध्याय के आतुर रक्षा स्तोत्र का उच्चारण करें। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृताः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्नि रक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरश्चिरपातु विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ एता देहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि।
त्रयोदशोऽध्यायः। अथातः स्नेहाध्ययं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः साङ्ख्यैः सङ्ख्यातसङ्ख्यैः सहासीनं पुनर्वसुं जगद्हितार्थं पप्रच्छ वह्निवेशाः स्वसंशयम्। किं योनयः कति स्नेहाः के च स्नेहगुणा पृथक् कालानुपाने केकस्य कति काश्च विचारणाः कति मात्रा कथं मानाः काचे केषुपदिश्यते कश्च केभ्यो हितस्नेहाः प्रकर्षा स्नेहने च कः स्नेह्याः के न च स्निग्धा अस्निग्धा अतिस्निग्धलक्षणं किं पाणात् प्रथमं पीते जीर्णे किञ्च हिताहितं ते मृदुक्रूरकोष्ठाः काव्यापदाः सिद्धयश्चर्काः अच्छे संशोधने च एव स्नेहे का वृत्तिरिष्यते विचारणाः केषु योज्या विधिना केन तत्प्रभो स्नेहस्य मितविज्ञान ज्ञानम् इच्छामि वेदितुम्। अथ तत्संशयेच्छत्ता प्रत्युवाच पुनर्वसुः स्नेहानां द्विधा सौम्य योनिः स्थावरजङ्गमाः तिलं प्रियालमिषुकौ बिभीतक् श्वित्राभैरेरण्डमधूकसर्षपाः कुसुम्भबिल्वारकमूलकातसी निकोचकाक्षोरकरञ्जक्षिगृकाः स्नेहाशयास्थावरसौनितास्तथा स्युजङ्गमा मत्स्यमृगासपक्षिणाः तेषां दधिक्षीरघृतामिषं वसा स्नेहेषु मज्जा च तथोपदिश्यते सर्वेषां तैलजातानां तिलतैलं विशिष्यते बलार्थे स्नेहने चाग्र्यम् एरण्डं तु विरेचने कटूष्णं तैलमेरण्डं वातश्लेष्महरं गुरु कषायस्वादुदिक्तैश्रयोजितं पित्तहन्त्रपि सर्पिस्तैलं वसामज्जा सर्वस्नेहोत्तमा मताः एषु च एव उत्तमं सर्पिः संस्कारस्य अनुवर्तनात् घृतं पित्तानिलहरं रसशुक्रौजसां हितं निर्वापणं मृदुकरं स्वरवर्णप्रसादनं मारुतघ्नं न च श्लेष्मवर्धनं बलवर्धनं त्वच्चम् उष्णं स्थिरकरं तैलं योनिविशोधनं विद्धभग्न आहतभ्रष्ट योनिकर्णशिरोरुजि पौरुषोपचये स्नेहे व्यायामे चैष्यते वसा बलशुक्ररसश्लेष्म मेदो मज्ज विवर्धनाः मज्जाविशेषतो अस्नां च बलकृत्स्नेहने हिताः सर्पी शरदि पातव्यं वसा मज्जा च माधवे तैलं प्रावृषिण अत्युष्ण शीते स्नेहं पिबेत् नरः वातपित्ताधिको रात्रौ उष्णे च पिबेत् नरः श्लेष्माधिको दिवा शीते पिबेत् च अमलाभास्करे अत्युष्णे वा दिवा पीतो वातपित्ताधिकेन वा मूर्छां पिपासाम् उन्मादं कामलां वा समीरयेत् शीते रात्रौ पिबत् स्नेहं नराश्लेष्माधिकोऽपि वा अनाहम् अरुचिं शूलं पाण्डुतां वा स्पृच्छति जलम् उष्णं घृते पेयं युषस्तेले अनुशस्यते वसामज्ञोस्तु मण्डाः स्यात् सर्वेष्णुमुष्णमथाम्बुवा ओदनश्च विलेपी च रसो मांसं पयोदधि यवागौ सुपशाकौ च युषा काम्बलिकखडाः सक्तवस्तिलपिष्टं च मद्यं लेहास्तथैव च भक्षम् अभ्यञ्जनं पस्तिस्तथा च उत्तरबस्तयाः गण्डुषाः कर्णतैलं च नस्तकर्णाक्षितर्पणं चतुर्विंशतिरेति एताः स्नेहस्य प्रविचारणाः अच्छपेयस्तु यस्नेहो न तामारुर्विचारणां स्नेहस्य सभिषग्दष्टाः कल्पप्राथमिककल्पिकाः रसेश्रोपहिताः स्नेहाः समासव्यासयोगिभिः षड्भिस्त्रिषष्टिधा संख्यां प्राप्नोत् क्लैश्च केवलाः एवं एताश्चतुष्षष्टिः स्नेहानां प्रविचारणा ओकऋतुव्याधिपुरुषान् प्रयोज्या जानता भवेत् अहोरात्रम् आहाकृत्स्नम् अर्धाहं च प्रतीक्षते प्रधाना मध्यमा ह्रस्वा स्नेहमात्रा जरां प्रति इति तिस्रा समुद्दिष्टा मात्रा स्नेहस्य मानताः तासां प्रयोगान् वक्ष्यामि पुरुषं प्रति प्रभुतस्नेहनित्या ये क्षुत्पिपासा सहा नराः पावकश्च उत्तमबलो येषां ये च उत्तमा बले गुल्मिना सर्पदष्टाश्च विसर्प उपहताश्च ये उन्मत्ताः कृच्छमुत्ताश्च गाढवर्चस एव च पिबेयुरुत्तमां मात्रां तस्याः पाणे गुणाश्शृणु विकाराच्छमयतेषां शीघ्रं सम्यक् प्रयोजिता दोषानुकर्षणी मात्रा सर्वमार्गानुसारिणी बल्या पुनर्नवकरी शरीरेन्द्रियचेतसाम् अरुष्कस्फोटपीडका कण्डुपामाभिरार्दिताः कुष्टिनश्च प्रमीडाश्च वातशोणितकाश्च ये न अतिबहुवाशिनश्च एव मृदुकोष्ठास्तथैव च पिबेर्युमध्यमां मात्रां मध्यमाश्च अपि ये बले मात्रेषां मन्दविभ्रंशा न च अतिबलहारिणी सुखेन च स्नेह इति शोधनार्थे च युज्यते ये तु वृद्धाश्च बालाश्च सुकुमारा सुघोषिताः रिक्तकोष्ठत्वमहितं येषां मन्दाग्नयश्च ये ज्वरातिसारकासाश्च येषां चिरस्य समुत्थिताः स्नेहमात्रां पिबेयुस्ते रस्वां ये च अवराबले परिहारे सुखा च येषां मात्रा स्नेहन ब्रूहणि वृष्या बल्या निराबाधा चिरं चपि अनुवर्तते वातपित्तप्रकृतया वातपित्तविकारिणाः चक्षुकामाक्षताक्षिणा वृद्धा बालास्तथा बलाः
आयुप्रकर्षकामाश्च बलवर्णस्वरार्थिनाः पुष्टिकामा प्रजाकामा सौकुमार्या अर्थिनश्चर्ये दीप्त्योजस्मृतिमेधा अग्निबुद्धीन्द्रियबलार्थिनाः पिबेयुसर्पिरातश्रद्धाः शस्त्रविषाग्निभिः प्रबुद्धश्लेष्ममेधस्काश्चलस्थूलगलोदराः वातव्याधिरभिभिष्टा वातप्रकृतयश्चर्ये बलं तनुत्वं लघुतां दृढतां स्थिरगात्रतां स्निग्धश्लक्ष्णतनुत्वक्तं ये च काङ्कान्तिदेहिनाः कृमिकोष्ठा क्रूरकोष्ठा तथा नाडीभिरर्दिताः पिबेयुषितले काले तैलं तैलोचिताश्चर्ये वातातपसः ये च रुक्षा भारार्ध्वकर्षिताः संशुष्करेतो रुधिरा निष्पीतकफमेधसाः अस्ति सन्धिशिरास्नायु मर्मकोष्ठमहारुजाः बलवात् मारुतो येषां हानि च वृत्य तिष्ठति महच्चक्निबलं येषां वसा सात्म्याश्रये नराः तेषां स्नेहयितव्यानां वसापानं विधीयते दीप्तघ्नया क्लेशसः घस्मराः स्नेहसेविनाः वातार्ताः क्रूरकोष्ठाश्च स्नेह्या मज्जानमाप्नुयुः येभ्यो हितो यो यस्नेहा स परिकीर्तिताः स्नेहनस्य प्रकर्षौ तु सप्तरात्र त्रिरात्रकौ स्वेद्याः शोधयितव्याश्च रुक्षा वातविकारिणाः व्यायाममध्यश्रीनित्या स्नेहा स्यूर्ये च चिन्तकाः संशोधनाद्रुते येषां रुक्षणं सम्प्रवक्ष्यते न तेषां स्नेहनं शस्तम् उत्सन्न कफमेधसाम् अभिषन्नानुगुदा नित्यं मन्दाग्नयश्चर्ये तृष्णामूर्छा परिताश्च गर्भिण्यास्ताभिशोषिणाः अन्नद्विष्टच्छर्दयन्तो जठरां गरार्दिताः दुर्बलाश्च प्रतान्ताश्च स्नेहग्लानामदातुराः न स्नेह्याः वर्तमानेषु न नस्तावै बस्तिकर्मसु स्नेहपानात् प्रजायन्ते तेषां रोगाः सुदारुणाः पुरुषं ग्रथितं वृक्षं वायुर्प्रगृणो मृदुः पक्ताखरत्वं रोक्षं च गात्रस्य स्निग्धलक्षणं वातानुलोम्यं दीप्तोऽग्निर्वर्चः स्निग्धमसौहतं मार्दवं स्निग्धताचङ्गे स्निग्धानामुपजायते पाण्डुता गौरवं जाड्यं पुरुषस्य विपक्वता तन्द्रीररुचिरुत्क्लेशाः स्यादति स्निग्धलक्षणं द्रवोष्णम् अनविश्यन्ति भोज्यम् अन्नं प्रमाणताः न अतिस्निग्धमसङ्कीर्णं श्वः स्नेहं पातुमिच्छिता पिबेत् संशोणं स्नेहम् अन्नकाले प्रकाङ्क्षिताः शुद्ध्यर्थं पुनराहारे नैषे जीर्णे पिबेत् नरः उष्णोदकोपचारी स्यात् ब्रह्मचारी क्षपाशयाः शकृत्मुत्र अनिल उद्गारणुदीर्णांश्च न धारयेत् व्यायाम उच्चैरवचनं क्रोधशोकौ हिमातपौ वर्जयेत् प्रवातं च सेवेत् शयनासनं स्नेहं पीत्वा नरस्नेहं प्रतिभुञ्जान एव च स्नेहं मिथ्योपचाराद्धिजायन्ते दारुणा गदाः मृदुकोष्ठस्त्रिरात्रेण स्निह्यत्यक्षोपसेवया स्निह्यति क्रूरकोष्ठस्तु सप्तरात्रेण मानवः गुडम् इक्षुरसमस्तु क्षीरम् उल्लोडितं दधि पायसं कृशरां सर्पीः काश्मर्यत्रिफलारसं द्राक्षारसं पिलुरसं जलम् उष्णम् अथापि वा मद्यं वा तरुणं पीत्वा मृदुकोष्ठो विरिच्यते विरेचयन्ति न एतानि क्रूरकोष्ठं कदाचन भवति क्रूरकोष्ठस्य ग्रहण्यत्युल्बणालिला उदीर्णपित्ताल्पकफा ग्रहणी मन्दमारुता मृदुकोष्ठस्य तस्मात् स सुविरेच्यो नरस्मृताः उदीर्णपित्ताग्रहणी यस्य च अग्निबलं महत् भस्मी भवति तस्याशु स्नेहपितो अग्नितेजसा स जग्ध्वा स्नेहमात्रां तामोजा प्रक्षारयन् बलि स्नेहाग्निरुत्तमां तृष्णां स उपसर्गाम् उदीरयेत् नालं स्नेहसमृद्धस्य शमयान्न सुगुरुवपि स चेत् सुषितं सलिलं नासादयति दह्यते यथैवाशीविषः कक्षम् अध्यगाः स्वविषाग्निना अजीर्णे यदि तु स्नेहे तृष्णा स्याच्छरदयेद्भिषक् शीतोदकं पुनः पीत्वा भुक्त्वा रुक्षान्नमुल्लिखेत् न सर्पि केवलं पित्ते पेयं सामे विशेषता सर्वं हि अनुरजेद्देहं हत्वा संज्ञां च मारयेत् तन्त्रां सौत्क्लेश अनाहो ज्वरास्तम्भो विसंज्ञता कुष्ठानि कण्डुपाण्डुत्वं शोभार्शंस्य रुचिस्तृषा जठरं ग्रहणी दोषाः स्थैमित्यं वाक्यनिग्रहाः शूलम् आमप्रदोषाश्च जायन्ते स्नेहविभ्रमात् तत्रापि उल्लेखनं शस्तं स्वेदाकालप्रतीक्षणं प्रतिव्याधिबलं बुद्ध्वा संस्रणम् एव च तक्रारिष्टप्रयोगश्च वृक्षपानान्नसेवनं मूत्राणां त्रिफलायाश्च स्नेहव्यापत्तिभेषजम् अकाले च अहितश्चैव मात्रया न च योजिताः स्नेहो मिथ्योपचाराश्च व्यापद्येत् अतिसेविताः स्नेहात् प्रस्कन्दनं जन्तुरस्त्रीरात्रौ परतः पिबेत् स्नेहवद्द्रवम् उष्णं च त्रयं भुक्त्वा रसौदनम् एकाहो पुरतस्तद्वद् भुक्त्वा प्रच्छर्दनं पिबेत् स्यात् संशोधनार्थी ये वृत्तिस्नेहे विरक्तिवत् स्नेहद्विषाः स्नेहनित्या मृदुकोष्ठाश्च ये नराः क्लेशाः सह मध्यनित्यास्तेषाम् इष्टाभिचारणा
लावतैत्तिरमायुर्हंस वाराः कौकुटाः गव्याजोरोभ्रमात्यस्याश्च स्नेहनेहिताः यवकोलकुलथाश्च स्नेहाः स गुडशर्कराः दाडिमं दधि सव्योषं रससंयोगसङ्ग्रहाः स्नेहयन्ति तिला पूर्वं जग्धा स्नेहसह फाणिताः कृशराश्च बहुस्नेहास्तिलकाम्बलिकास्तथा फाणितं शृङ्गबेरं च तैलं च सुरया सह पिबेदृक्षो भृतेर्मांसेर्जीर्णे श्रियाश्च भोजनं तैलं सुरायामण्डेन वसां मज्जानमेव वा पिबन्स फाणितं क्षीरं नरा स्नेह्यति वातिकाः धारोष्णं स्नेहसंयुक्तं पीत्वा सशर्करं पयाः नरस्नेह्यति पीत्वा वा सरं दद्धा स फाणितं पाञ्चप्रसृतिकी पेया पायसो माषमिश्रकाः क्षीरसिद्धो बहुस्नेहाः स्नेहयेदच्चिरात्नरं सर्पिस्तैलवसा मज्जा तण्डूलप्रसृतैः श्रुता पाञ्चप्रसृतिकी पेया स्नेहणमिच्छिता शोकरो वारसा स्निग्धा सर्पी लवणसंयुताः पीतो द्विवासरे यत्नात् स्नेहयेदच्चिरात्नरं ग्राम्य अणुपोदकं मांसं गुडं दधि पयस्तिलान् कुष्टिशोथि प्रमेहि च स्नेहनेन प्रयोजयेत् स्नेहयेर्यथार्हं तान् सिद्धैः स्नेहयेद्विकारिभिः पिप्पलिभिर्हरितत्या सिद्धे त्रिफलायापि वा द्राक्षामलकयूषाभ्यां दद्ना च अम्लेन साधयेत् व्योषगर्भं विषक्स्नेहं पीत्वा स्नेह्यति तन्नराः यवकोलकुलत्थानां रसाक्षारासुरा दधि क्षीरसर्पिश्रतत्सिद्धं स्नेहनीयं घृतोत्तमं तैलमज्जावसा सर्पिर्बदरत्रिफलारसैः योनिशुक्रप्रदोषेषु साधयित्वा प्रयोजयेत् गृह्णात्यम्बु यथा वस्त्रं प्रस्रवत्यधिकं यथाग्निं जीर्यति स्नेहस्तथा स्रवति चाधिकाः यथा वोक्षेद्यमृत्पिण्डिमासिक्तं त्वरया जलं स्रवति स्रंसते स्नेहस्तथा त्वरितसेविताः लवणोपहिता स्नेहाः स्नेहयत्यच्चिरात्नरं तद्वदभिषन्द्य रुक्षं च सूक्ष्मम् उष्णं व्यवायि च स्नेहम् अग्रे प्रयुञ्जित ततः स्वेदम् अनन्तरं स्नेहस्वेदोपपन्नस्य संशोधनम् अथेतरत् तत्र श्लोकः स्नेहाः स्नेहविधिः कृत्स्नव्यापत्तिसिद्धिः स भेषजा यथा प्रश्नं भगवता व्याद्युतां चान्द्रभागिना इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्नेहाध्यायो नाम त्रयोदशोऽध्यायः चतुर्दशोऽध्यायः अथात स्वेदाध्यायं व्याख्यास्यामः इति अस्माः भगवानात्रेयः अथ स्वेदा प्रवक्ष्यन्ते यैर्यथावत् प्रयोजितैः स्वेदसाध्याः प्रशाम्यन्ति गदा वातकफात्मकाः स्नेहपूर्वं प्रयुक्तेन स्वेदनवजिते अनिले पुरीशमुत्ररेतांसि न सज्जन्ति कथञ्चन शुष्कान्यपि हि काष्ठानि स्नेहस्वेदोपपादनैः नमयन्ति यथान्यायं किं पुनर्जीवतो नरान् रोगऋतुव्याधितापेक्षो नक्तूष्णो अतिमृदुर्न च द्रव्यवान् कल्पितो देशे स्वेदाकार्यकरो मताः व्याधौ शीते शरीरे च महान् स्वेदो महाबले दुर्बले दुर्बलस्वेदो मध्यमे मध्यमोहिताः वातश्लेष्मणि वाते वा कफे वा स्वेद इष्यते स्निग्धवृक्षस्तथा स्निग्धो वृक्षश्चापि उपकल्पिताः आमाशय गते वाते कफे पक्वाशयाश्रिते वृक्षपूर्वाहितस्वेदा स्नेहपूर्वस्तथैव च वृषणो हृदयं दृष्टि स्वेदयेत् मृदुनैव वा मध्यं वंशनो शेषम् अङ्गाव्यम् इष्टिताः सुशुद्धेर्नक्तैः पिण्ड्या गोधूमानम् अथापि वा पद्मोत्पलपलाशैर्वा स्वेद्या सवृत्य चक्षुषि मुक्तावलिभिः शीताभिः शीतलैर्भाजनैरपि जलार्द्रैर्जलैर्हस्तैः स्विद्यतो हृदयं स्पृशेत् शीतशूलव्युपरमे स्तम्भगौरवनिग्रहे सञ्जाते मार्दवं स्वेदे स्वेदनाद् विरतिर्मता पित्तप्रकोपो मूर्छा च शरीरसदनं तृषा दाहस्वराङ्गदौर्बल्यम् अतिस्विन्नस्य लक्षणम् उक्तस्तस्याश्रुतियेयो ग्रीष्मैको सर्वशो विधिः सोऽतिस्विन्नस्य कर्तव्यो मधुरा स्निग्धशीतलाः कषायमद्यनित्यानां गर्भिण्या रक्तपित्तिनां पित्तिनां सतिसाराणां वृक्षाणां मधुमेहिनां विदग्धभ्रष्टबध्नानां विषमद्यविकारिणां श्रान्तानां नष्टसौज्ञानां स्थूलानां पित्तमेहिनां तुष्यतां क्षुधितानां च क्रुद्धानां शोच्यतामपि कामल्योदिराणां च एव शतानाम् अड्ढरोगिणां दुर्बल अतिविशुष्काणाम् उपक्षिणाम् ओजसां तथा विषक्तैर्मिरिकाणां च न स्वेदम् अवतारयेत् प्रतिशाये च कासे च हिक्काश्वासेष्वलाघवे कर्णमन्याशिरशूले स्वरभेदे गलग्रहे अर्दित एकांग सर्वांग पक्षाघाते विनामके कोष्ठ अनाह विबन्धेषु मूत्राघाते विजृम्भके पार्श्वपृष्ठकटि कुक्षिसंग्रहे गृध्रसीषु च मूत्रकृच्छ्रे महत्त्वे च मुष्कयोरङ्गमर्दके पादजालूरुरुजङ्गार अतिसंग्रहे श्वयत्वापि
खल्लिश्वामेषु शीते च वेपथौ वातकण्टके सङ्कोचायां शूलेषु स्तम्भगौरवसुप्तिषु सर्वाङ्गेषु विकारेषु स्वेदनं हितमुच्यते। तिलमाशकुलत्थाम्लघृततैलामिषोदनैः पायसैः कृशरैर्मांसैः पिण्डस्वेदं प्रयोजयेत्। गोखरो उष्टवराहश्वक्रुब्धिः सत्तुषैर्यवैः सिकतापांशुपाषाणकरीषायसपूटकैः श्लेष्मिकान् स्वेदयेत् पूर्वैर्वातिकान् समुपाचरेत्। द्रव्याणि एतानि शस्यन्ते यथा स्वं प्रस्तरेष्वपि भगृहेषु च जेन्ताकेषु भूगृहेषु च जेन्ताकेषु उष्णगर्भगृहेषु च विधुमङ्गारतप्तेषु स्वभ्यक्ता स्विद्यते सुखं। ग्राम्याणुपोदकं मांसं पयो बस्तिर्शिरस्तथा वराहमद्यपित्तासृक्स्नेहबत्तिलतण्डुलाः इत्येतानि समुत्पाद्य नाडीस्वेदं प्रयोजयेत्। देशकालविभागज्ञयुक्त्यपेक्षाभिषक्तमाः वारुणामृतक एरण्डशीघ्रमूलकसर्षपैः भासावंशङ्करजाङ्करपत्रैरश्मन्तकस्य च शोभाञ्जकस्य सैरेयमालती सुरसार्जकैः पत्रैरुत्क्वाथ्य सलिलं नाडीस्वेदं प्रयोजयेत्। भूतिकपञ्चमूलाभ्यां सूरया दधिमस्तुना मूत्रेणाम्लैश्च सस्नेहैर्नाडीस्वेदं प्रयोजयेत्। एत एव च निर्यूहाः प्रयोज्या जलकोष्ठके स्वेदनार्थं घृतक्षीरतैलकोष्ठंश कारयेत्। गोधूमशकलैर्चूर्णैर्यवान् अमलसंयुतैः सस्नेह किण्वलवणैरुपनाः प्रशस्यते। गन्धैः सुरायाः किण्वेन जीवन्त्या शतपुष्पयाः उमया कुष्ठतैलाभ्यां युक्तया च उपनाहयेत्। चर्मभिश्च उपनद्धव्या सलोमभिर्पूतिभिः उष्णवीर्यैरलाभे तु कौशेयाभिकाषटकैः रात्रौ बद्धं दिवा मुञ्चेत् मुञ्चेद्रात्रौ दिवा कृतं विदाह परिहारार्थं स्यात् प्रकर्षस्तु शीतले। शङ्करः प्रस्तरो नाडी परिषेको अवगाहनं जेन्ताको अश्मग्नाकर्षु कुटिभूकुम्भिक एव च कूपहोलाकित्येते स्वेदयन्ति त्रयोदश तानि यथावत् प्रवक्ष्यामि सर्वाणि एव अनुपूर्वशाः। तत्र वस्त्रान्तर इत्येतर वस्त्रान्तरितैर्वा पिण्डैर्यथोक्तैरुपस्वेदनं शङ्करस्वेद इति विद्यात्। शूक शमिधान्य पूलाकाणां वेशवारपायसकृशरोत्करादिकादीनां वा प्रस्तरे कौशेयाविकारेत्तर प्रच्छदे पञ्चाङ्गुलो उरुबुकारकपत्रप्रच्छदे वा स्वभ्यक्तसर्वागत्रस्य शयानस्योपस्वेदनं प्रस्तरस्वेद इति विद्यात्। स्वेदनद्रव्याणां पुनर्मूलफलपत्रशृङ्गादीनां मृगशुकूणपिशीतशिरस्पदादीनाम् उष्णस्वभावानां वायथार्हम् अम्ललवणस्नेहोपसंहितानां मूत्रक्षीरादीनां वा कुम्भ्यां बाष्पम् अनुवृदं मन्त्याम् उत्क्वथितानां नाड्यां शरेशिकावंशदलकरञ्जार्कपत्रान्यतमकृतया गजाग्रहस्तसंस्थानया व्यामदीर्घया वा व्यामचतुर्भागाष्टभाग मूलाग्रपरिणाहस्रोतसा सर्वतो वातहरपत्रसवृत्तछिद्रया विस्तृर्वा विनामितया वातहरसिद्धस्नेहाभ्यक्तगात्रो बाष्पम् उपहरेत्। बाष्पो हि अनुजृगामि विहतचण्ड वेगसत्त्वचमविदहन सुखं स्वेदयति नाडीस्वेदः। वातिक उत्तरवातिकानां पुनर्मूलादीनाम् उत्क्वाथैः सुखोष्णैः कुम्भीरवर्षणकाः प्रनाडीर्वा पूरयित्वा यथार्ह सिद्धस्नेहाभ्यक्तगात्रं वस्त्रावच्छिन्नं परिषेचयेत् इति परिषेकाः। वातहर उत्क्वाथक्षीरतैलघृतपिशितरसोष्णसलिलकोष्ठाकावगास्तु यथोक्त एव अवगाहाः। अथ जेन्ताकं चिकीर्षुर्भूमिः परीक्षेत् तत्र पूर्वस्यां दिशुत्तरस्यां वा गुणवती प्रशस्ते भूमिभागे कृष्णमधुरमृत्तिके सुवर्णमृत्तिके वा परिवाप पुष्करण्यादीनां जलाशयानामन्यतमस्य कूले दक्षिणे पश्चिमे वा सूपतीर्थे समसुविभक्त भूमिभागे सप्ताष्टौ वा अरत्निरुपक्रम्योदकात् प्राङ्मुखात् मुखं वाभिमुखतीर्थं कुटागारं कारयेत्। उत्सेदविस्तारतः परमरत्निः षोडश समन्तात् सुवृत्तं मृत्कर्म सम्पन्नं मणेकवतायनम् अस्य कूटागारस्यान्तः समन्ततो भित्तिमरत्निविस्तारोत्सेधां पिण्डिकां कारयेद्। आकापटात् मध्ये चस्य कूटागारस्य चतुष्किंक्वमात्रं पुरुषप्रमाणं मृत्मयं कन्दुसंस्थानं बहुसूक्ष्मछिद्रम् अङ्गारककोष्ठस्तम्भं सपिधानं कारयेत्। तं च खादिराणाम् अश्वकर्णादीनां वा काष्ठानां पूरयित्वा प्रदीपयेत्। स यदा जानीयात् साधुदग्धानि काष्ठानि गतधूमान्यवतप्तं च केवलम् अग्निना तदग्निगृहं स्वेदयोग्येन च ऊष्मणा युक्तमिति तत्रैनं पुरुषं वातहर अभ्यक्तगात्रं
वस्त्रावच्छन्नं प्रवेशयेत् प्रवेशयंष्टम् अनुविशिष्यात् सौम्य प्रविश्य कल्याणाय रोग्याय चेति प्रविश्य चैनां पिण्डिकाम् अहिधूय पार्श्वापर पार्श्वाभ्यां यथा सुखं शयिताः न च त्वया स्वेदमूर्छा परितेनपि सता पिण्डिकेशा विमुक्तव्या प्राणोच्छ्वासात् भ्रश्यमाणो हि अतः पिण्डी अवकाशात् भरमणि अधिगच्छन् स्वेदमूर्छापरितयाः सद्यः प्राणजय्याः तस्मात् पिण्डिकामेनां न कथञ्चन मुञ्चेत्थः त्वं यदा जानीयाः विगता अभिषन्दम् आत्मानं सम्यक् प्रसृत स्वेदपिच्छं सर्वस्रोतो विमुक्तं लघुभूतम् अपगत विबन्ध स्तम्भ सुविप्ते दना गौरवम् इति ततस्तां पिण्डिकाम् अनुसरन् द्वारं प्रपद्येत् यथा निष्क्रम्य च न सहसा चक्षुषोः परिपालनार्थं शीत उदक उपस्पृश्येथाः अपगत संताप क्लमस्तु मुहूर्तात् सुखोष्णेन वारिना यथान्ययं परिषिक्तोऽश्मियः इति जेन्ताकस्वेदः शयानस्य प्रमाणेन घनाम् अश्ममयीं शिलां तापयित्वा मारुतग्निर्दारुभिः सम्प्रदीपितैः व्योपज्य सर्वान् अंगार प्रोक्ष चयोष्णवारिना तां शिलामथ कुर्वित कौशेया विकसंस्ताराम तस्यां स्वभ्यक्त सर्वांगाः स्वप्न स्विद्यति न सुखं कौरवा अजिन कौशेय प्रावाराध्यैः सुसंवृतः इत्युक्तोष्मग्नस्वेदाः कर्षस्वेदाः प्रवक्ष्यते स्नानैस्तस्याधः कर्षुं स्थानविभागवित् दीप्तैर्धूमैरङ्गारैस्तां कर्षुं पूरयेत् ततः तस्याम् उपरि शय्यायां स्वप्नस्विद्यति न सुखम् अन्त्युत्सेदविस्तारां वृत्ताकारम् अलोचनां घनभित्तिं कुटिं कृत्वा कुष्ठाद्यै सम्प्रलेपयेत् कुटिमध्ये विषक्षय्यां स्वास्तीर्णाम् उपकल्पयेत् प्रावाराजिनकौशेयकुथकम्बलगौलकैः हसन्तिकाभिरङ्गारपूर्णाभिस्ताञ्च सर्वशाः परिवार्यान्तरारोहते भक्ताः स्विद्यते सुखं य एवाश्मघनस्वेद विधिर्भूमौ स एव तु प्रशस्तायां निवातायां समायाम् उपदिश्यते कुम्भिं वातः रक्वाथ पूर्णां भूमौ निखाणयेत् अर्धभागं त्रिभागं वा शयनं तत्र चोपरि स्थापयेत् आसनं वा पीनाति सान्द्रपरिच्छदम् अथ कुम्भ्यां सुसन्तप्तान् प्रक्षिपेद यशो गुणान् पाषाणान् वोष्मणा तेन ततस्थाः स्विद्यति न सुखं सुसंवृताङ्ग स्वभ्यक्ताः स्नेहिरनिलनाशनैः कूपं शयनविस्तारं द्विगुणं च पिबेदतः देशे निवाते शस्ते च कुर्याद् अन्ताः सुमार्जितं हस्तेष्वगो खरौष्टानां करिषेर्दग्धपूरिते स्ववच्छन्नाः संस्तीर्णो अभ्यक्ता स्विद्यति न सुखम् भीतिकान्तु करिषाणां यथोक्तानां प्रदीपयेत् शयनान्ताः प्रमाणेन शय्याम् उपरि तत्र च सुदग्धायां विधूमायां यथोक्ताम् उपकल्पयेत् स्ववच्छन्नाः स्वपंस्तन्त्राभ्यक्ताः स्विद्यति न सुखं होलाकस्वेदा इत्येष सुखा प्रोक्तो महर्षिणा इति त्रयोदशविधः स्वेदो अग्निगुणसंश्रयः व्यायाम उष्णसदनं गुरुप्रावरणं शुधा बहुपाणं भयक्रोध अवुपनाः आवातपाः स्वेदयन्ति दुषयतानि नरम् अग्निगुणाद्रुते इत्युक्तौ द्विधा स्वेदा संयुक्तो अग्निर्गुणैर्नवा एकांग सर्वांगता स्निग्धो वृक्षस्तथैव च इति एतत्त्रिविधं द्वन्द्वं स्वेदम् उद्दिश्य कीर्तितं स्निग्धाः स्वेदैरुपक्रम्याः स्विन्नाः पथ्याशनो भवेत् तदाह स्विन्नगात्रस्तु व्यायामं वर्जयेत् नरः तत्र श्लोकः स्वेदो यथा कार्यकरो हितो येभ्यश्च यद्विधाः यत्र देशे यथा योग्यो देशो रक्षश्च यो यथा स्विन्नति स्विन्नरूपाणि तथा अतिस्विन्नं भेषजम् अस्विद्याः स्वेद्ययोग्याश्च स्वेदद्रव्याणि त्रयोदशविधः स्वेदो विना दशविधो अग्निना संग्रहेण च षट् स्वेदाः स्वेदाध्याये निदर्शिताः स्वेदाधिकारे यद्वाच्यम् उक्तम् एतत् महर्षिणा शिष्यैस्तु प्रतिपत्तव्यम् उपदेष्टा पुनर्वसुः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्वेदाध्यायो नाम चतुर्दशोऽध्यायः पंचदशोऽध्यायः अथात उपकल्पनीयमध्यायं व्याख्यास्यामः इति स्मः भगवानात्रेयः इह खलु राजानां राजामात्रम् अन्यं वा विपुलद्रव्यं वमनं विरेचनं वा पायितुम् एकामेन भिषजा प्राग् एव औषधपानात् संभारा उपकल्पनीया भवन्ति सम्यक् च एव हि गच्छत्यौषधे प्रतिभोगार्थः व्यापन्ने च औषधे व्यापदाः परिसंख्याय प्रतिकारार्थः न हि सन्निकृष्टे काले प्रादुर्भूता याम आपादि सत्यपि क्रयाक्रये सुकर्माशु
संभरणम औषधानां यथावद इति। एवं वादिनं भगवन्तम् आत्रेयम् अग्निवेश उवाच ननु भगवन् आदावेव ज्ञानवता यथा प्रतिविधातव्यं यथा प्रतिविहिते सिद्ध एदव औषधम् एकान्तेन सम्यक् प्रयोगनिमित्ता हि सर्वकर्मणां सिद्धिरिष्टा व्यापच्चा सम्यक् प्रयोगनिमित्ता अथ सम्यक् सम्यक् च समारब्धं कर्म सिद्ध्यति व्यापद्यते वा नियमेन तुल्यं भवति ज्ञानम् अज्ञानेन इति। तम उवाच भगवान् आत्रेयः शक्यं तथा प्रतिविधा तुमस्माभिरस्माद् विद्धेर्वा अपि अग्निवेश तथा प्रतिविहिते सिद्धेद औषधम् एकान्तेन तच्च प्रयोगसौष्ठमो उपदेष्टुं यथावत् न हि कश्चित् अस्ति य एतद् एवम् उपदिष्टम् उपधारयितुम् उत्सहेत् उपधार्य वा तथा प्रतिपत्तुं प्रयोक्तुं वा सूक्ष्माणि हि दोषभेषज देश काल बल शरीर आहार सात्म्य सत्व प्रकृति वय सामवस्थान्तराणि यान्युनानि चिन्त्यमानानि विमल विपुल बुद्धेरपि बुद्धिम् आकुलीकुर्युः किं पुनरल्पबुद्धेः तस्माद् उभयम् एतद् यथावत् उपदेक्ष्यामः सम्यक् प्रयोगं च औषधानां व्यापन्नानां च व्यापत्साधनानि सिद्धि उषोत्तरकालम्। इदानीं तावत् संभारान् विविधान् अपि समासेन उपदेक्ष्यामः तद्यथा दृढं निवातं प्रवातैकदेशं सुखप्रविचारमण उपत्यकं धूमातप जल रज सामण भिगमन नियमन इष्टानां च शब्दस्पर्श रूप गंधानां स ओदन पानो धूखल मुसल वर्चाः स्थान स्थान भूमि महानसं वास्तुविद्या कुशलः प्रशस्तं गृहमेव तावत् पूर्वम् उपकल्पयेत्। ततः शील शौचाचार अनुराग दाक्ष्य प्रादक्षिण्य उपपन्नानुपचार कुशलान् सर्वकर्मसु पर्यवदातान् सुपौदन पाचक स्नान तक संवाहक उत्थापक संवेशक औषध पेशकांश परिचारकान् सर्वकर्म स्वप्रतिकूलान् तथा गीतवादीव उल्लापक श्लोक गाथाख्यायिका इति हास्य पुराण कुशलनाम् अभिप्राय ज्ञानम् उमताश्च देशकालविदः पारिषद्यांश्च तथा लावक पिञ्जल शश हरिनैला हरिण ऐन काल पुच्छक मृगमातृ कोरभ्राण गामदोदग्धिं शीलवतीमनाम् आतुरां जीवत्सां सुप्रतिविहित तृणशरण पाणीयां पात्र्याचमणियोदक कोष्ठमणि घट पिठरपयोग कुंभी कुंभ कुंडर शराव दर्वी कटोपदंजन परिपचन नमंथानं चर्म चैल सूत्र कार्पासो ओरनादिनी च शयन आसनादिनी च उपन्यस्त्रुम्भंगार प्रतिग्राहिणी सुप्रयुक्तास्तरण उत्तर प्रच्छदोपधानानि सोपाश्रयाणि संवेषण उपवेशन स्नेहस्वेदाभ्यंग प्रदेह परिषेक अनुलेपन वमन विरेचन स्थापन अनुवासन शिरो विरेचन मूत्र उच्चार कर्मणाम उपचार सुखानि सुप्रक्षालितोपधानाश्च सुश्लक्षण खर मध्यमा दृषदाः शास्त्राणि शस्त्राणि च उपकरणार्थानि धूमनेत्रं च बस्तिनेत्रं च उत्तरबस्तिकं च कुशहस्तकं च तुलां च मानभाण्डं च घृततैल वसामज्ज क्षोद्र फणित लवण इंधन ओदक मधु सीधु सुरा सौवीरक तुषोदक मैरेय मेदक दधि दधिमंड उदस्विध्यान्याम्ल मूत्राणि च तथा शालिषष्टिक मुद्गमाश यवतील कुलत्थ बदर मृद्विक काश्मर्य परुषक अभयामलक विवितकानि नानाविधानि च स्नेहस्वेदोपकरणानि द्रव्याणि तथैव ऊर्ध्वाहार अनुलोमिक उभयभाञ्जी संग्रहणीय दीपनीय पाचनीय उपशमनीय वातहरादि समाख्यातानि च औषधानि इति यच्चान्यदपि किञ्चिद्व्यापदाः परिसंख्याय प्रतिकारार्थम् उपकरणं विद्यात् यच्च प्रतिभोगार्थं तत्तद् उपकल्पयेत्। ततस्तं पुरुषं यथोक्ताभ्यां स्नेहस्वेदाभ्यां यथार्हम् उपपादयेत् तं च एदमिन्नन्तरे मानसः शारीरो वा व्याधिः कश्चित् तीव्रतरः सहसा अभ्यागच्छतमेव तावद् अस्य उपवार्तयितुं यतेत। ततस्तं उवापर्त्य तावन्तम् एव एनं काल तथा विधेन एव कर्मणोपचारेत्। ततस्तं पुरुषं स्नेहस्वेदुपपन्नम् अनुपहत मन समीक्ष सुकोषितं सुप्रजीर्णभक्तं शिरस्नातम् अनुलिप्तगात्रं स्नग्मिन् अनुपहत वस्त्र संवीत देवता अग्नि द्विज गुरु वृद्ध वैद्यान
अर्चि तवत्मिष्टे नक्षत्र तिथि करण मुहूर्ते कारयित्वा ब्राह्मणान् स्वस्ति वाचनं प्रयुक्ताभिराशिर्भिर् अभिमंत्रितां मधुमधुकसैंधव फलित उपहितां मदनफलकषायमात्रां पायेत्। मदनफलकषायमात्रा तु खलु सर्वसंशोधनमात्राप्रमाणानि च प्रतिपुरुषम् अपेक्षितव्यानि भवन्ति। यावद्धि यस्य संशोधनं पीतं दोषहरणयोपपद्यते न च अतियोगाय तावदस्य मात्रप्रमाणं वेदितव्यं भवति। पीतवन्तं तु खलु एनं मुहूर्तम् अनुकाङ्क्षेत् तस्य यदा जानीयात् स्वेदप्रादुर्भावेन दोषं प्रविलीनम् आपद्यमानं लोमहर्षेण च स्थानेभ्यः प्रचलितं कुक्षिसमाध्माप्यनेन च कुक्षिम् अनुगतं रुल्लासस्य श्रवणाभ्याम् अपि च ऊर्ध्वमुखीभूतम् अथास्मै जानुसमं संबाधं सुप्रयुक्तास्तरेण उत्तरप्रच्छदोपधानं सोपाश्रयमासनम् उपवेष्टुं प्रयच्छेत। प्रतिग्रहांशोपचारयेत् लालाटप्रतिग्रहे पार्श्वोपग्रहणे नाभिप्रपीडने पृष्ठोन्मर्दने चाणापत्रपणियाः सुहृदो अनुमतः प्रयेतरन्। अथेनम् अनुशिष्यात् विवृतोष्टतालुकण्ठो न अतिमहता व्यायामेन वेगानुदीर्ण उदीरणय किञ्चिदवनम्य ग्रीवामूर्ध्वं शरीरम् उपवेगं प्रवृतान् प्रवर्तयन् सुपरिलिखितनखाभ्याङ्गम् अङ्गुलिभ्याम् उत्पलकुमुद सौगन्धिकनालैर्वा कण्ठम् अभिस्पृशन् सुखं प्रवर्तयेत् स्वेति स तथाविधं कुर्यात्। ततोऽस्य वेगान् प्रतिग्रह गतान् अवेक्षतावहितः वेगविशेषदर्शनाद्धि कुशलो योगायोगातियोग विशेषानुपलभेत्। वेगविशेषदर्शी पुनः कृत्यं यथार्हम् अवबुद्धेत लक्षणेन तस्माद् वेगान् अवेक्षातावहिताः। तत्रामुन्ययोग विशेषज्ञानानि भवन्ति। तद्यथा अप्रवृत्तिः कुतश्चित् केवलस्य वा अपि औषधस्य विभ्रंशो विबन्धो वेगानाम् अयोगलक्षणानि भवन्ति। काले प्रवृत्तिरनति महती व्यथा यथाक्रमं दोषहरं स्वयं च अवस्थानम् इति योगलक्षणानि भवन्ति। योगेन तु दोषप्रमाणविशेषेण तीक्ष्णमृदु मध्यविभागो ज्ञेयः। योगाधिक्येन तु फेनिलरक्तचन्द्रिकोपगमनम् इति अतियोगलक्षणानि भवन्ति। तत्र निमान उपद्रवान् विद्यात् अध्मानन् परिकर्तिका परिस्रावो हृदयस्य उपसरणम् अंगग्रहो जीवादानं विभ्रंशः स्तम्भाः क्लमश्चेति उपद्रवाः। योगेन तु खलु एनं छर्दितवन्तम् अभिसमीक्ष्य सुप्रक्षालितपाणिपादास्यं मुहूर्तम् आश्वास्य स्नेहिक वैरेचनिक उपशमनीयानां धूमानामन्यतमं सामर्थ्यताः पाययित्वा पुनरेव उदकम् उपस्पर्शयेत्। उपस्पृष्टोदकं चैनं निवातम् आगारम् अनुप्रवेश्य संवेश्य चानुशिष्यात् च उच्चैर्भाष्यम् अत्याशनम् अतिस्थानम् अतिचङ्क्रमणं क्रोधशोक हिम आतपवश्याय अतिप्रवातान् यानयानं ग्राम्यधर्मम् अस्वप्नं निशीस्तिवा स्वप्नं विरुद्धाजीर्णसात्म्यकालप्रमितानि हीनगुरु विषमभोजन वेगसन्धारणादिरणम् इति भावानेतान् मनसाप्यसेवमानाः सर्वमहो गमयस्वेति स तथा कुर्यात्। अथ एनं सायाह्ने परेबाण्णि सुखोदकपरिषिक्तं पुराणानां लोहितशालितण्डुलानां स्वक्लिन्नां मण्डपूर्वां सुखोष्णं यवागुं पायेत् अग्निबल अभिसमीक्ष्य। एवं द्वितीये तृतीये च अन्नकाले चतुर्थे तु अन्नकाले तथा विधानम् एव शालितण्डुलानाम् उत्स्विन्नं विलेपिम् उष्णोदकद्वितीयं यामस्नेहलवणम् अल्पस्नेहलवणां वा भोजयेत्। एवं पंचमे षष्ठे च अन्नकाले सप्तमे तु अन्नकाले तथा विधानमेव शालीनां द्विप्रसृतं सुसिन्नम् ओदनम् उष्णोदकानुपानं तनुना तनुस्नेहलवण उपपन्नेन मुद्गयूषेण भोजयेत्। एवं अष्टमे नवमे च अन्नकाले दशमे तु अन्नकाले लावकपिञ्जलादीनाम् अन्यतमस्य मांसरसेन ओदकलावणिकेन न अतिसारवता भोजयेत् उष्णोदकानुपानम्। एवं एकादशे द्वादशे च अन्नकाले अत ऊर्ध्वम् अन्नगुणान् क्रमेण उपभुञ्जानाः सप्तरात्रेण प्रकृतिभोजनमागच्छेत्। अथ एनं पुनरेव स्नेहस्वेदाभ्याम् उपपाद्यान् उपहत मनसमभिसमीक्ष्य सुकोषितं सुप्रजीर्णभक्तं कृतहोमबलिमङ्गलजप प्रायश्चित्तमीष्टे तिथि नक्षत्रकरणमुहूर्ते ब्राह्मणान् स्वस्ति वाचयित्वा तीव्रोत्कल्पम् अक्षमात्रं यथार्हालोडन
विनीतं पाययेत प्रसमीक्ष दोषभेषज देश काल बल शरीर आहार सात्म्य सत्व प्रकृती वय सामवस्थान्तराणि विकारांश सम्यक् विरिक्तं च एनं वमन उक्तेन धूमवर्जेन विधिनोपपादयेत् आबल वर्ण प्रकृति लाभात् बलवर्णोपपन्नं च एनम् उपहत मनस्सम अभिसमीक्ष सुकोषितं सुप्रजीर्णभक्तं शिरस्नातम् अनुलिप्तगात्रं स्नक्विणम् अनुपहत वस्त्र संवीत मनुरूपालङ्कार अलङ्कृतं सुहृदां दर्शयित्वा ज्ञातीनां दर्शयेत् अथैनं कामेष्वसृजेत् भवन्ति चत्र अनेन विधिना राजा राजमात्रोऽथवा पुनः यस्य वा विपुलं द्रव्यं स संशोधनमर्हति दरिद्रस्त्वापादं प्राप्य प्राप्तकालं विशोधनं पिबेत् कामम् असंवृत्य संभाराणपि दुर्लभम् न हि सर्वं मनुष्याणां सन्ति सर्वे परिच्छदाः न च रोगान् बाधन्ते दरिद्राणपि दारुणाः यद्यच्छक्यं मनुष्येण कर्तुम् औषधमापदि तत्तत्सेव्यं यथाशक्ति वसनन्यशनानि च मलापहरं रोगहरं बलवर्णप्रसादनं पीत्वा संशोधनं सम्यक् आयुषा युज्यते चिरम् तत्र श्लोकः ईश्वराणां वसुमतां वमनं सविरेचनं संभाराय यद् अर्थं च समानीय प्रयोजयेत् यथा प्रयोज्या मात्राया यद्योगस्य लक्षणं योगातियोगैर्योश्च दोषाये चोऽपि उपद्रवाः यदस्सेव्यं विशुद्धेन यश्च संसर्जनक्रमाः तत्सर्वं कल्पनाध्याये व्याजहार पुनर्वसुः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने उपकल्पनीयो नाम पञ्चदशोऽध्यायः। षोडशोऽध्यायः अथातश्चिकित्साप्राभृतिम् अध्यायं व्याख्यास्यामः इति अस्माः भगवानात्रेयः। चिकित्साप्राभृतो धीमान् शास्त्रवान् कर्मतत्पराः नरं विरेचयति यन् स योगात् सुखमश्नुते यं वैद्यमानित्वबोधो विरेचयति मानवं स्वतियोगादयोगाच्च मानवो दुःखमश्नुते दौर्बल्यं लाघवं ग्लानिर्व्याधीनाम् अनुतो रुचिः रुद्वर्णशुद्धि शुतृष्णा काले वेगप्रवर्तनं बुद्धीन्द्रियमनःशुद्धि मारुतस्य अनुलोमता सम्यक् विरिक्तलिङ्गानि काय अग्निश्च अनुवर्तनं ष्ठीवनं हृदयशुद्धिरुत्क्लेशा श्लेष्मपित्तयोः आत्मानमरुचिश्चर्दिर्दौर्बल्यम् अलाघवम् जङ्गोरुसदनं तन्द्रास्तैमित्यं पीनसागमाः लक्षणान्यविरिक्तानां मारुतस्य च निग्रहः विटपित्तकफवातानामागतानां यथाक्रमं परं स्रवति यद्रक्तं मेदो मांसोदकोपं निश्लेष्मपित्तम् उदकं शोणितं कृष्णमेव वा दृश्यतो मारुतार्थस्य स्वति योगाः प्रमुह्यताः ममने अतिकृते लिङ्गान् एतानेव भवन्ति ऊर्ध्वगावातरोगाश्च वाग्रहाश्चाधिको भवेत् चिकित्सा प्राभृतं तस्मात् उपेयाच्छरणं नरः युञ्जात्य एनमत्यन्तम् आयुषा च सुखेन च अविपाको रुचिस्थौल्यं पाण्डुतां गौरवं क्लमः पीडकाकोटकण्डूनां सम्भवोऽतिरेव च आलस्य श्रमदौर्बल्यं दुर्गन्ध्यम् अवसादकाः श्लेष्मपित्तसमुत्क्लेशो निद्रानाशो अतिनिद्रता तन्द्राक्लैब्यमबुद्धित्वम् अशस्त स्वप्नदर्शनं बलवर्णप्रणाशश्च तृप्यतो ब्रूहणैरपि बहुदोषस्य लिङ्गानि तस्मै संशोधनं हितम् ऊर्ध्वं चैवानुलोमं च यथा दोषं यथा बलम् एवं विशुद्धकुष्ठस्य कायाग्निरभिवर्धते व्याधयश्चोपशाम्यन्ति प्रकृतिश्च अनुवर्तते इन्द्रियाणि मनोबुद्धिर्वर्णाश्चस्य प्रसीदति बलं पुष्टिरपत्यं च वृषदा च जायते चरां कृच्छ्रेण लभते चिरं जीवत्यानामयाः तस्मात् संशोधनं काले युक्तियुक्तं पिबेत् नरः दोषः कदाचित् कुप्यन्ति जिता लङ्घनपाचनैः जिता संशोधनैर्ये तु न तेषां पुनरुद्भवाः दोषाणां च ध्रुमाणां च मूले अनुपहते सति रोगाणां प्रसवानां च गतानामागतिर्ध्रुवाः भेषजक्षपिते पथ्यम् आहारैरेव ब्रूहणं घृतमांसरसक्षीररुद्रयुषोपसंहितैः अभ्यङ्गुत्सादनैः स्नानैः निरोहैः सानुवासनैः तथा स लभते शर्म युज्यते चायुषा चिरम् अतियोगान् बद्धानां सर्पिप्पाणं प्रशस्यते तैलं मधुरकैः सिद्धम् अथवा अपि अनुवासनं यस्य त्वयोगस्थं स्निग्धं पुनः संशोधयेत् नरं मात्राकालबलापेक्षी स्मरन् पूर्वम् अनुक्रमं स्नेहने स्वेदने शुद्धौ रोगा संसर्जने च ये जायन्ते मार्गविहिते तेषां सिद्धिषु साधनं जायन्ते हेतुवैषम्याद् विषमा देहधातवाः हेतुसाम्यात् समास्तेषां स्वभावो परमा सदा प्रवृत्तिर्हेतुर्भावानां न निरोधे अस्ति कारणं केचित् तत्रापि मन्यन्ते हेतुं हेतोरवर्तनम्
एवं उक्तार्थम आचार्यम अग्निवेशो अभ्यभाषत। स्वभाव परमे कर्म चिकित्सा प्राभृतस्य किम भेषजेर विर्षमाण धातुन कान समे कुरुते भिषक। का वा चिकित्सा भगवन् किमर्थं वा प्रयुज्यते। तच्छिष्यवचनं श्रुत्वा व्याजहार पुनर्वसुः। श्रूयतामत्र सा सौम्य युक्तिर्दृष्टा महर्षिभिः। न नाशकारणाभावात् भावानां नाशकारणं न्यायते नित्यकस्यैव कालस्यात्ययकारणं। शीघ्रगत्वाद्यथा भूतस्तथा भावो विपद्यते। निरोधे कारणं तस्य नास्ति नैवान्यथा क्रिया। या विक्रियाभिर्जायन्ते शरीरे धातवः समाः सा चिकित्सा विकाराणां कर्म तद्भिषजां स्मृतम्। कथं शरीरे धातूनां वैषम्यं न भवेदिति समानां च अनुबन्धाः स्यादित्यर्थं क्रियते क्रिया। त्यागात् विषमहेतूनां समानां चोपसेवनात् विषमानानुबध्नन्ति जायन्ते धातवः समाः। समैस्तु हेतुभिर्यस्मात् धातून् सञ्जनयेत् समान्। चिकित्सा प्राभृतस्तस्मात् दाता देहसुखायुषां। धर्मस्यार्थस्य कामस्य नृलोकस्य उभयस्य च दाता सम्पद्यते वैद्यो दानात् देहसुखायुषां। तत्र श्लोकः चिकित्सा प्राभृतगुणो दोषा यश्चेतराश्रयः। योगायोगतियोगानां लक्षणं शुद्धिसंश्रयं बहुदोषस्य लिङ्गानि संशोधनगुणाश्चर्ये। चिकित्सासूत्रमत्रञ्च सिद्धिर्व्यापत्तिसंश्रयं या च युक्तिचिकित्सायं यं चार्थं कुरुते भिषक्। चिकित्सा प्राभृते अध्याये तत्सर्वम् अपदत् मुनिः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने चिकित्सा प्राभृत्यो नाम षोडशोऽध्यायः समाप्तः। कल्पनाचतुष्कः। आतुरक्षास्तोत्र। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां। नागापिशाचगन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माज्ञा घ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वस्तुनिवासाश्च पान्तु त्वान्ते नमस्कृताः। पान्तु त्वान् मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा। पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च। सोमो व्यानन् अपानन्ते पर्जन्याभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं। चक्षु सूर्य दिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव। रेतस्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खाणिते पान्तु देहं तव वसुन्धरा। वैश्वानरश्चिर पातु विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ। एता देहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। धन्यवाद।